ऊर्जा साक्षरता मिशन मॉड्यूल संख्या तृतीयाये स्वागतम्। निश्चयेन भवान् अभियन्ता नास्ति, परन्तु अस्मिन् मॉड्यूल द्वारा अहं भवन्तम् ऊर्जायाः अवगमनस्य किञ्चित् अभियन्तां करिष्यामि। यतः वयं सर्वे ऊर्जायाः विषये बहुवारं भिन्नेन प्रकारेण वक्ष्यामः। अस्माकं प्रत्येकस्य ऊर्जायाः मापनं कथं भवति इति विषये किञ्चित् ज्ञानं भवतु इति महत्त्वपूर्णः विषयः। ऊर्जायाः घटकं किं? साधु, अतः एतत् विचारं स्थापयामः। ऊर्जायाः घटकं किं? परन्तु ततः पूर्वम् अहं भवन्तं केचन अतीव मूर्खप्रश्नाः पृच्छामि। अहं जानामि भवन्तः उत्तरं जानन्ति इति। यथा भवन्तः प्रतिदिनं कियत् शाकं क्रीणन्ति? कियत्? अर्ध केजी वा, केजी वा, किमपि किल? अतः भारस्य घटकं किम्? अथवा भवन्तः यत् शाकं क्रीणन्ति तस्य भारः किलोग्राम् रूपेण माप्यते। अग्रिमः विषयः अस्ति यत् भवन्तः प्रतिदिनं कियत् दुग्धं क्रीणन्ति, कियत् क्षीरं क्रीणन्ति। भवन्तः लीटर् दृष्ट्या दुग्धं क्रीणन्ति, सत्यं किल? अतः तत् भिन्नं घटकं किलोग्राम्, लीटर्। किमन्यत्? गृहात् विपण्यं यावत् कियत् दूरं गच्छन्ति? कियत् दूरं? तर्हि गृहात् विपण्यपर्यन्तं दूरं कथं माप्यते? भवन्तः एतत् किलोमीटर् रूपेण मापयन्ति किल? अतः एते त्रयः घटकाः। भवन्तः पूर्वमेव किलोग्राम् विषयं जानन्ति, लीटर् विषयं जानन्ति। किलोमीटर् पर्यन्तं वयं पूर्वमेव जानीमः किल? एकं प्रश्नम् अपि पृच्छामि। भवन्तः यत् विद्युत् दीपं गृहे उपयुञ्जन्ते तस्य सर्वाधिकसामर्थ्यं किम् अस्ति? तस्य सर्वाधिकसामर्थ्यं किम् अस्ति? किमिदं? साधु, अहं जाने, निश्चयेन एतत् सर्वे जानन्ति। एकं बल्ब इतीदं 20 वैट्, 30 वैट्, 40 वैट्, 50 वैट् वा भविष्यति। अतः भवन्तः बल्ब इत्यस्य सर्वोच्च सामर्थ्यं व्याट् दृष्ट्या मापनं कुर्वन्ति किल? सः सामर्थ्यस्य घटकः अस्ति। पश्यन्तु, सर्वे एतत् जानन्ति। अतीव सरलम्। अधुना एकः अन्तिमः प्रश्नः। मासे कियत् विद्युत् उपभोगं कुर्वन्ति? कियत् विद्युत्? किम्? अतः यदा अहं वदामि यत् भवन्तः कियत् विद्युत् परिमाणम् उपयुञ्जन्ते तत् मापनं कर्तुम् अर्हन्ति। तस्य मापनं कथं कुर्मः? तत्रैव अस्माकं विद्युद्देयके अस्ति। अहं निश्चयेन जाने सर्वे विद्युद्देयकं पूरयन्ति। अवश्यं केचन जनाः साक्षात् यच्छन्ति इति कारणेन न पश्यन्ति। अधिकांशजनाः तद् दापयन्ति। अतः भवन्तः प्रतिमासं यत् विद्युत् शक्तिम् उपयुञ्जन्ते तत् यूनिट् रूपेण दीयते किल? अतः उदाहरणार्थम् अस्मिन् विधेयकस्य 20अधिक-2000 फेब्रुवरी मासे 94 यूनिट् उपभोगः भवति। अतः विद्युत् मापनस्य घटकं यूनिट् भवति। सरलं न वा? स्मर्तुं सुलभम्। भवन्तः विद्युत् कथं मापयन्ति? यूनिट्स् द्वारा। अतः कानिचन गृहाणि 100 यूनिट्, 200 यूनिट्, 500 यूनिट् इत्यस्य उपयोगं कर्तुं शक्नुवन्ति। यदि भवन्तः बहु दूषिताः सन्ति तर्हि भवन्तः 1000 यूनिट् अपि उपयोक्तुं शक्नुवन्ति। उदाहरणं गृह्णीमः यत्र ऊर्जायाः घटकस्य विषयं किञ्चित् अधिकं विस्तरेण ज्ञास्यामः। अस्तु वा? साधु, अहं भवन्तं पृच्छामि, भवतः अवलोकनं किम्? यदि 20 वैट् बल्ब सर्वथा न प्रयुक्तः, यदि सर्वथा न प्रयुक्तः, बल्ब 20 वैट् एव तिष्ठति किल? यदि भवान् पेटिकायां स्थापयति अथवा तस्य उपयोगं न करोति, बल्ब सदा 20 वैट् भवति। अतः बल्ब इत्यस्य सामर्थ्यं तदेव। भवता प्रयोगः कृतः वा न वा, सर्वदा तथैव तिष्ठति किल? द्वितीयं 20 वैट् बल्ब यदि सर्वथा न प्रयुक्तः तर्हि विद्युत् न उपभुज्यते। तथा च भवान् 20 वैट् बल्ब क्रीणाति, कुत्रचित् स्थापयति वा धारके स्थापयति, परन्तु तस्य उपयोगं न करोति। कियत् विद्युत् उपभोगं करिष्यति तत्? शून्यं, यतः त्वं तस्य उपयोगं न करोषि। 20 वैट् बल्ब यदि सर्वथा न प्रयुक्तः तर्हि विद्युत् न उपभुङ्क्ते। तृतीयं महत्त्वपूर्णम् अवलोकनं। यदि 20 वैट् बल्ब यदा केचन घण्टाः उपयुज्यते, इदानीं 20 वैट् बल्ब अस्ति, भवान् केचन घण्टाः यावत् तस्य उपयोगं करोति, इदं प्रकाशयति। यदि 20 वैट् बल्ब केचन घण्टाः यावत् उपयुज्यते तर्हि तस्य किञ्चित् विद्युत् उपभोगः भवति। स्पष्टं वा? अहं किं वदन् अस्मि? यदा भवन्तः सामर्थ्यं किञ्चित् समयं योजयन्ति तदा ऊर्जा भवति। सरलं किल? अतः ऊर्जायाः घटकं कालः गुणयतु सामर्थ्यम् एव। अतः सामर्थ्यं गुणयतु कालः किल?
सः ऊर्जायाः घटकम् अस्ति। अतः सामर्थ्यं व्याट् इत्यनेन माप्यते इति भवन्तः जानन्ति। भवतः बल्ब् इत्यस्य सामर्थ्यं 20 व्याट् 30 व्याट् वा किल। कालः बल्ब् उपयोगस्य कालः प्रतिदिनं 5 घण्टाः, प्रतिदिनं 2 घण्टे, प्रतिदिनं 3 घण्टाः। स एव समयः यदा भवन्तः तान् एकत्र गुणयन्ति किं लभते। सामर्थ्यस्य घटकं व्याट् अस्ति, समयस्य घटकः अवर् वर्तते। भवन्तः तान् एकत्र स्थापयन्ति, ततः ऊर्जायाः घटकम् अथवा विद्युत् घटकं व्याट् अवर् भवति WH। अतीव सरलं न वा। ऊर्जायाः घटकं किं व्याट् अवर्, सामर्थ्यं कालेन गुणिता। साधु अस्माकं विद्युत् उपभोगस्य गणनां कुर्मः। पुनः अतीव सरला युक्तिः, सामान्यजनः अपि तत् कर्तुं शक्नोति। सर्वे एतत् कर्तुं शक्नुवन्ति। दत्तस्य उपकरणस्य विद्युत् उपभोगस्य गणना का भवति तत् कुर्मः। अतः 100 व्याट् बल्ब् 0 घण्टां यावत् कार्यं करोति। कियत् ऊर्जा उपभुज्यते, भवन्तः कियत् विद्युत् उपभोगं कुर्वन्ति, 0 किल। सामर्थ्यं समयेन गुणिता। समयः 0 अस्ति, अतः 0 गुणयतु 100 0 व्याट् अवर्। यदि 100 व्याट् बल्ब् 1 घण्टां यावत् कार्यं करोति तर्हि तस्य कियत् ऊर्जोपभोगः भविष्यति। 100 गुणयतु 1 100 व्याट् अवर्। सरलम्। तृतीयः सन्दर्भः, यदि 100 व्याट् बल्ब् 10 घण्टाः कार्यं करोति तर्हि मापनं कुर्वन्तु यत् भवान् प्रतिदिनं 10 घण्टानाम् उपयोगं करिष्यति तर्हि 1000 व्याट् अवर् भविष्यति। अतीव सरलं किल। भवन्तः स्वस्य सर्वेषाम् उपकरणानां कृते एतत् गणितं कर्तुं शक्नुवन्ति। उपकरणस्य सामर्थ्यं ज्ञातव्यं, भवन्तः यत् घण्टाम् उपयुञ्जन्ते तत् ज्ञातव्यं, तान् एकत्र गुणयन्तु। सः व्याट् अवर् अस्ति, तथा च व्याट् अवर् विद्युत् घटकं भवति। साधु अधुना अन्यत् उदाहरणं ददामि। अहं विद्युतः एकं सामान्यं घटकं प्रति आगमिष्यामि। यूनिट्। एकं यूनिट् किम्? एकं यूनिट् वस्तुतः 1000 व्याट् अवर् अस्ति। 1000 व्याट् अवर् 1 किलो व्याट् अवर् अस्ति। यदा कदापि 1000 भवति वयं तत् किलो इति वदामः। यथा एतत् गृह्णीमः, 1000 मीटर् 1 किलोमीटर् इत्यस्य समम् अस्ति। 1000 ग्राम् 1 किलोग्राम् इत्यस्य समम् अस्ति। अतः 1000 किम् अभ्यनुशास्ति, तत् के इति। के इत्यस्य किलो इत्यर्थः, किलो इत्यस्य 1000 इत्यर्थः। अतः 1 किलो व्याट् अवर् किम् अभ्यनुशास्ति, 1000 व्याट् अवर् यत् 1 विद्युत् घटकम् अस्ति। सरलं न वा। अतः 1000 व्याट् अवर् इतीदं 1 किलो व्याट् अवर् इत्यस्य समं। संक्षेपेण 1 kWh अस्ति, यत् विद्युत् घटकस्य 1 यूनिट् इत्यस्य समम् अस्ति। एतावत् सुलभं स्मर्तुं 1000 व्याट् अवर् सुलभा गणना किल। महान्। अतः मम प्रियप्रश्नः अस्ति यत् भवान् यथार्थतया विद्युत् घटकस्य गणनां कर्तुं शक्नोति इति अवगम्य, किलो व्याट् अवर् दृष्ट्या ऊर्जायाः घटकम् अवगम्य भवतः मनसि किम् आयाति। भवन्तः तस्य विषये उत्तमभावम् अनुभवन्ति वा। इदानीम् ऊर्जायाः घटकं जानन्ति इति तस्य गणनां कर्तुं शक्नुवन्ति इति, अथवा भवन्तः तस्य विषये दुःखम् अनुभवन्ति वा ऊर्जायाः घटकं जानन्ति इति। किम्? भावनाः सर्वाः भवतः सन्ति। याः भावनाः आगच्छन्ति केवलम् अवलोकयन्तु। एतत् व्याख्यानं स्पोकन् ट्युटोरियल् टीम् IIT बाम्बे इत्यनेन अनुवादितं, डब् च कृतम् अस्ति।